नमस्सर्वेभ्यः सुसायञ्च। अद्य संस्कृतसाहित्य इतिहासे रूपकाणाम् इतिहासं पठामः। तत्र आदौ क्रिस्तोः पूर्वं चतुर्थशताब्द्यां वा तृतीयशताब्द्यां वा भासः 13 रूपकाणि लिखितवान्। तानि एतानि सन्ति: स्वप्नवासवदत्तं, प्रतिज्ञायोगन्धरायणं, चारुदत्तम्, अविमारकं, प्रतिमानाटकम्, अभिषेकनाटकम्, ऊरुभङ्गं, पाञ्चरात्रं, मध्यमव्यायोगः, कर्णभारं, दूतवाक्यं, दूतघटोत्कचं, बालचरितं च। तत्र स्वप्नवासवदत्तं, प्रतिज्ञायोगन्धरायणं, चारुदत्तम्, अविमारकं च लोककथा आश्रित्य लिखितवान्। रामायणमाश्रित्य प्रतिमानाटकम्, अभिषेकनाटकं च लिखितवान्। महाभारतमाश्रित्य कर्णभारं, दूतवाक्यं, दूतघटोत्कचं, मध्यमव्यायोगः, पाञ्चरात्रम्, ऊरुभङ्गं च लिखितवान्। बालचरितं विष्णुपुराणसम्बद्धं वर्तते। क्रिस्तोः पूर्वं द्वितीयशताब्द्यां पतञ्जलिमुनेः व्याकरणमहाभाष्ये कंसवधः बलिबन्धः चेति रूपकद्वयस्य उल्लेखः वर्तते। भरतमुनेः नाट्यशास्त्रे लक्ष्मीस्वयंवरम् इति रूपकस्य अपि उल्लेखः दृश्यते। क्रिस्तोः पूर्वं प्रथमशताब्द्यां कालिदासः मालविकाग्निमित्रं, विक्रमोर्वशीयम्, अभिज्ञानशाकुन्तलं चेति नाटकत्रयं लिखितवान्। क्रिस्तोः पश्चात् प्रथमशताब्द्याम् अश्वघोषः शारीपुत्रप्रकरणं नाम प्रकरणं लिखितवान्। शूद्रकः मृच्छकटिकं नाम प्रकरणं लिखितवान्। तदानीं प्रथमशताब्द्याः उत्तरार्धे, द्वितीयशताब्द्याः पूर्वार्धे वा वररुचिः उभयाभिसारिका नाम बाणं लिखितवान्। ईश्वरदत्तः धूर्तविडसंवादः नाम बाणं लिखितवान्। श्यामिलकः पादताडितकं नाम बाणं लिखितवान्। बोधायनः भगवदज्जुका नाम प्रहसनं लिखितवान्। षष्ठशताब्द्याः पूर्वं दिङ्नागः कुन्दमालां लिखितवान्। सप्तमशताब्द्यां महेन्द्रवर्मा उत महेन्द्रविक्रमः मत्तविलासप्रहसनं नाम प्रहसनं लिखितवान्। विशाखदत्तः मुद्राराक्षसं नाम रूपकं लिखितवान्। हर्षवर्धनः प्रियदर्शिका नाम नाटिका, रत्नावली नाम नाटिका, नागानन्दं नाम नाटकं च लिखितवान्। सप्तमशताब्द्यामेव भट्टनारायणः वेणीसंहारं नाम नाटकं लिखितवान्। शक्तिभद्रः कैरळीयराजा वर्तते। शक्तिभद्रः आश्चर्यचूडामणि, उन्मादवासवदत्ता चेति रूपकद्वयं लिखितवान्। सप्तमशताब्द्याः उत्तरार्धे
उत्तरार्धे अष्टमशताब्द्याः पूर्वार्धे च कुलशेखरवर्मा नाम कैरलीयः सुभद्राधनञ्जयं तपती संवरणं चेति रूपकद्वयं लिखितवान्. सोऽपि राजा एव. अष्टमशताब्द्यां भवभूतिः महावीरचरितं मालतीमाधवम् उत्तररामचरितं चेति तत्र महावीरचरितम् उत्तररामचरितं च नाटकं वर्तते. मालतीमाधवं प्रकरणं वर्तते. भवभूतेः साक्षात् नाम श्रीकण्ठः इत्यस्ति. अष्टमशताब्द्यामेव अनङ्गहर्षः तापसवत्सराजं नाम रूपकं लिखितवान्. अनङ्गहर्षस्य मात्रराजः इत्यपि नाम अपरनाम वर्तते. नवमशताब्द्यां मुरारिः सः बालवाल्मीकि इति नाम्नि प्रसिद्धः अस्ति. मुरारिः अनर्घराघवं नाम रूपकं लिखितवान्. नवमशताब्द्यामेव राजशेखरः कर्पूरमञ्जरी, विद्धसालभञ्जिका, बालरामायणं, बालभारतं चेति रूपकचतुष्टयं लिखितवान्. दशमशताब्द्यां क्षेमीश्वरः चण्डकौशिकं नाम रूपकं लिखितवान्. एकादशतमशताब्द्यां क्षेमेन्द्रः कनकजानकी चित्रभारतं चेति रूपकद्वयं लिखितवान्. एकादशशताब्द्यामेव दामोदरमिश्रः हनुमन्नाटकम् इति एकं नाटकं लिखितवान्. तद् बहु बृहद् वर्तते, अतः महानाटकम् इत्यपि हनुमन्नाटकं प्रसिद्धं वर्तते. महानाटकम् इति नाम्नि अपि. एकादशशताब्द्यामेव कृष्णमिश्रः प्रबोधचन्द्रोदयम् इति एकं रूपकं लिखितवान्. बिल्हणः कर्णसुन्दरी इति एकां नाटिकां लिखितवान्. द्वादशतमशताब्द्यां काञ्चनाचार्यः धनञ्जयविजयं नाम नाटकं लिखितवान्. रामचन्द्रसूरिः नळविलासः, सत्यहरिश्चन्द्रः, कौमुदीमित्रानन्दं चेति रूपकत्रयं लिखितवान्. रामचन्द्रसूरिः. द्वादशतमशताब्द्यामेव वत्सराजः त्रिपुरदाहं नाम डिमं लिखितवान्. समुद्रमथनं नाम समवकारं लिखितवान्. रुक्मिणीहरणं नाम ईहामृगं लिखितवान्. हास्यचूडामणि नाम प्रहसनमपि लिखितवान्. डिमस्य उदाहरणं वर्तते त्रिपुरदाः, समवकारस्य समुद्रमथनं, ईहामृगस्य रुक्मिणीहरणं, प्रहसनस्य हास्यचूडामणि. लेखकः वत्सराजः. द्वादशतमशताब्द्यामेव जयसिंहसूरिः हिम्मीरमदमर्दनं नाम रूपकं लिखितवान्. त्रयोदशशताब्द्यां जयदेवः उत पक्षधरमिश्रः, सः पीयूषवर्षः इति नाम्नि अपि प्रसिद्धः वर्तते. जयदेवः, पक्षधरमिश्रः, पीयूषवर्षः एक एव. सः प्रसन्नराघवं नाम रूपकं लिखितवान्. त्रयोदशशताब्द्यामेव रविवर्मा नाम कैरलीयः प्रद्युम्नाभ्युदयं नाम रूपकं लिखितवान्. त्रयोदशशताब्द्यामेव वेङ्कटनाथः वेदान्तदेशिकः वा सङ्कल्पसूर्योदयं नाम
रूपकं लिखितवान्। त्रयोदशशताब्द्याः उत्तरार्धे चतुर्दशतमशताब्द्याः पूर्वार्धे वा विद्यानाथः अगस्त्यः वा प्रतापरुद्रकल्याणं नाम रूपकं लिखितवान्। चतुर्दशतमशताब्द्यां विश्वनाथः सौगन्धिकाहरणं नाम व्यायोगं लिखितवान्। भास्करः उन्मत्तराघवं नाम अङ्गं लिखितवान्। पञ्चदशतमशताब्द्याम् उद्दण्डकविः मल्लिकामारुतं नाम प्रकरणं लिखितवान्। पार्वतीपरिणयं नाम वामनभट्टबाणस्य रूपकमपि पञ्चदशतमशताब्द्यामेव तस्य रचना अभवत्। एतदस्ति अयमस्ति रूपकाणाम् इतिहासः। पुनरेकवारं स्मरामः। कालिदासस्य कृतयः सन्ति रघुवंशं कुमारसम्भवम् इति महाकाव्यद्वयं, मेघदूतं ऋतुसंहारम् इति खण्डकाव्यद्वयं, विक्रमोर्वशीयं मालविकाग्निमित्रम् अभिज्ञानशाकुन्तलम् इति नाटकत्रयञ्च। कुमारदासस्य जानकीहरणमिति महाकाव्यं, भारवेः किरातार्जुनीयं, माघस्य शिशुपालवधं, श्रीहर्षस्य नैषधीयचरितम्। अनन्तरम् अश्वघोषस्य बुद्धचरितं, सौन्दरानन्दः, शारीपुत्रप्रकरणञ्च। तत्र बुद्धचरितं सौन्दरानन्दं महाकाव्यं खण्डकाव्यमस्ति। शारीपुत्रप्रकरणमिति प्रकरणम्। रत्नाकरस्य हरविजयमहाकाव्यं, शिवस्वामिनः कप्पणाभ्युदयं, क्षेमेन्द्रस्य दशावतारचरितं, मङ्खकस्य श्रीकण्ठचरितं, आनन्दवर्धनाचार्यस्य देवीशतकं, हेमचन्द्रस्य कुमारपालचरितं, पण्डितराजजगन्नाथस्य भामिनीविलासः, गङ्गालहरी, सुधालहरी, अमृतलहरी, करुणालहरी, लक्ष्मीलहरी, यमुनार्णवचम्बूः, आसफविलासः, प्राणाभरणं, जगदाभरणं, चित्रं। तत्र साहित्यग्रन्थाः एव। रसगङ्गाधरः अस्ति। तदतिरिच्य चित्रमीमांसाखण्डनं, मनोरमाकुचमर्दनम् इति। मङ्खकस्य श्रीकण्ठचरितं, श्रीहर्षस्य नैषधीयचरितं केवलं नास्ति, इतोपि खण्डनखण्डखाद्यम् इति ग्रन्थः अपि श्रीहर्षस्य वर्तते। पद्मगुप्तस्य नवसाहसाङ्गचरितं, बिल्हणस्य विक्रमाङ्गदेवचरितं, चौरपञ्चाशिका च। भट्टिनः शास्त्रकाव्यानि, रावणवधः भट्टिकाव्यम् इति उक्तं खलु। गोकुलनाथस्य भिक्षाटनकाव्यं, जयदेवस्य गीतगोविन्दं, दण्डिनः दशकुमारचरितम्, अवन्तिसुन्दरी कथा च। बाणभट्टस्य कादम्बरी, हर्षचरितं, चण्डीशतकं, भवभूतिनः उत्तररामचरितं, भवभूतेः उत्तररामचरितं, महावीरचरितं, मारुतिमाधवं। भासस्य उक्तं 13 रूपकाणि। मयूरभट्टस्य सूर्यशतकं, राजशेखरस्य
बालरामायणं कर्पूरमञ्जरी तस्य साहित्य अलङ्कारग्रन्थः वर्तते काव्यमीमांसा राजशेखरस्य। सोमेश्वरस्य कीर्तिकौमुदी काव्यं, विशाखदत्तस्य मुद्राराक्षसं, विष्णुशर्मणः पञ्चतन्त्रं, शूद्रकस्य मृच्छकटिकं, हर्षवर्धनः रत्नावली, नागानन्दः प्रियदर्शिका, क्षेमेन्द्रस्य बृहत्कथामञ्जरी, अप्पय्यदीक्षितः कुवलयानन्दः एव गच्छति। अद्यतनकक्षा समाप्ता। धन्यवादः।